हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा
चंद्राम हिरण्मयीम लक्ष्मीम जातवेदो महावह महावह जातवेदो लक्ष्मी मनपब्राह्मिनी यस्याम हिरण्यं पिण्डेयं तापस्वं पुरुषाणः अश्वपूर्वाम रथमध्यां हस्तिनाद प्रबोधिनी ऋजं देवीम् उपह्वये श्रीर्मा देवी जुषताम् सोऽस्मिताम् हिरण्यं प्राकारमात्रान् वरन्तीम् तृप्तान् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान् तामिहो बह्वये श्रियम् चन्द्रान् प्रभागाम् विशतान् वरन्तीम् श्रियम् लोके देवचिष्टामुदाराम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्राम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तराजाश्च बाह्या लक्ष्मी हेतु मां देव सख कीर्तिष्टमणिना सह आदुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं दधातु मे पादामलां ज्येष्ठाम लक्ष्मीर्नाशयाम्यः ृन्द सर्वान्यर्नुदमे गृहान्तुराधर्षान् नित्यमुष्टां ईश्वरीं सर्वभूतानां तामिहो बह्वये श्रियम् श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु सत्तामवाकोतिं वाचः सत्यमशीमहि अशूनां रूपमन्नस्य हरिश्रेष्ठयतां यशः सय मे कुले मातरम् पद्ममालिने मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिने सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो मम वः आर्द्राम् यत्करिणीम् यष्टिम् पिङ्गलाम् पद्ममालिने चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह महावह जातवेदो लक्ष्मी मनपगामिनी यस्याम् हिरण्यप्रभूतम् गावो दास्योऽश्वान् विन्देयम् पुरुषाणः देव्यै च विद्महे विष्णुपत्यै च धीमहि अन्नो लक्ष्मी प्रचोदयात् నామం మాత్రం తక్కువ మంది నిలబడుతుంది గట్టిగా నొంతెత్తి చెప్పాలి బోలో మహాలక్ష్మి మాతాకి గోరాంగనాథ భగవానికి Thank you.
శ్రేష్ట కామయే.